विष्णुर्विष्णुर्विष्णुः शन्नो मित्रः शं वरुणः जय श्री राम చెప్పండి ब्रह्मणे नमस्ते त्वमेवं प्रत्यक्षं ब्रह्मासि त्वमेवं प्रत्यक्षं ब्रह्म वदिष्यामि सदं वदिष्यामि सत्यं वदिष्यामि ब्रह्मावतु भक्तारभवतु अवतु माम् अवतु भक्तारम् ॐ शान्ति शान्ति शान्तिः सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपाद भूमिं विश्वतो वृत्तवान् दशाङ्गुलं पुरुष एवेदगुं यद्भूतं यच्च भव्यम् उदामृतत्वस्येषाणः विदन्नेनातिरोहति एतावानस्य महिमा अतो ध्यायागुश्च पूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वौ शासनानशने अभि तस्माद्विराड जायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वद वसन्तो अस्यासीदाज्यम् ग्रीष्मयुद्धः शरद्धविः सप्तास्यासन् परिधयः त्रिसप्तसमिधः कृताः देवा यद्यज्ञं तन्वानाः अवध्वन् पुरुषं सर्वहुतः रजः सामानि जग्निरे छन्दागुंसि जग्निरे तस्मात् यजस्तस्मादजायत जय श्री राम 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 जय श्री राम।